श्री गणेशाय नमः। सूर्यस्तोत्रम्। त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनि सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणम् अनावृतार्गलद्वारं त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकः त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्राह्मणा वेदपारगाः स्वशाखाविहितैर्मन्त्रैर्रचयत्रिशृणिगणार्चित तव दिव्यं रथं यान्त मनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः बालखिल्यादयः सिद्धा श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभवो वा यथा तव ज्योतींषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणां देवारीणां मदो येन नासितः सार्ङ्गधन्वनाम् त्वमादायांशुभिस्तेजो निधागे सर्वदेहिनां सर्वोषधिरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये यथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रवारा न कम्बलाः शीतवातार्दितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्ततेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपक्रियाः तत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रिविषां गणैः यदर्ह ब्रह्मणः प्रोक्तं सहस्रयुगसंमितं तस्य त्वनादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च
मन्वन्तराणां सर्वेषामीश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वत्तीधिति समुत्पन्ना नानावर्णा महाधनाः शैरावताः शासनयः कुर्वन्त्या भूतसम्प्लवम् कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यै कार्णवं सर्वं त्वं शोषयसि अस्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानु रंशुमाली वृषा कपिः विवस्वान् मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डकोरकोरभिः सूर्यः शरण्यो दिनकृत् तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आसुगामी तमोघ्नश्च हरिताश्वस्य कीर्त्यसे सप्तम्यामथवा षष्ट्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसा कुर्वत्यर्चनवन्दनं सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्ताः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातु ममितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहितो मैत्री यास्यान्या भूतमातरः ताश्च सर्वा नमस्यामि पान्तु मां शरणागतम् एवं स्तुतो महाराज भास्करो लोकभावनः ततो दिवाकरः प्रीतो दर्शयामास पाण्डवम् दीप्यमानः स्ववपुषा ज्वलन्निव हुतासनः त्वं भानो जगतस्तक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणम् अनावृतार्गलद्वारं त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकः त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्राह्मणा वेदपारगाः स्वशाखाविहितैर्मन्त्रैर्रचयत्रिशृणिगणार्चित तव दिव्यं रथं यान्तमनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु
त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः बालखिल्यादयः सिद्धा श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभवो वा यथा तव ज्योतींषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणां देवारीणां मदो येन नासितः सार्ङ्गधन्वनाम् त्वमादायांशुभिस्तेजो निधागे सर्वदेहिनां सर्वोषधिरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये यथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रवारा न कम्बलाः शीतवातार्दितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्ततेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपक्रियाः तत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रिविषां गणैः यदर्ह ब्रह्मणः प्रोक्तं सहस्रयुगसंमितं तस्य त्वनादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषामीश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वत्तीधिति समुत्पन्ना नानावर्णा महाधनाः शैरावताः शासनयः कुर्वन्त्या भूतसंप्लवम् कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यै कार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानु रंसुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डकोरकोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आसुगामी तमोघ्नश्च
हरिता स्वस्य कीर्त्यसे। सप्तम्यामथवा षष्ट्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरम्। न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसा कुर्वत्यर्चनवन्दनं सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्ताः सुखिनो भवन्ति चिरजीविनः। त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातु ममितः श्रद्धयार्हसि। ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहितो मैत्री यास्यान्याभूतमातरः ताश्च सर्वा नमस्यामि पान्तु मां शरणागतम्। एवं स्तुतो महाराज भास्करो लोकभावनः ततो दिवाकरः प्रीतो दर्शयामास पाण्डवम् दीप्यमानः स्ववपुषा ज्वलन्निव हुतासनः। त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनि सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणम् अनावृतार्गलद्वारं त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकः त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया। त्वामुपस्थाय काले तु ब्राह्मणा वेदपारगाः स्वशाखाविहितैर्मन्त्रैर्रचयितृष्णिगणार्चित तव दिव्यं रथं यान्त मनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः बालखिल्यादयः सिद्धा श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभवो वा यथा तव ज्योतींषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणां देवारीणां मदो येन नासितः सार्ङ्गधन्वनाम् त्वमादायांशुभिस्तेजो निधागे सर्वदेहिनां
सर्वौषधिरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये यथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा शुकयत्यग्निर्न प्रवारा न कम्बलाः शीतवातार्दितं लोकं यथा तव मरीचयः त्रयोदश द्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्ततेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपक्रियाः तत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रिविषां गणैः यदर्ह ब्रह्मणः प्रोक्तं सहस्रयुगसंमितं तस्य त्वनादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषामीश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वद्दीधिति समुत्पन्ना नानावर्णा महाधनाः शैरावताः शासनयः कुर्वन्त्या भूतसम्प्लवम् कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यै कारणवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानु रंसुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डकोरकोरभिः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आसुगामी तमोघ्नश्च हरिता स्वस्य कीर्त्यसे सप्तम्यामथवा षष्ट्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसा कुर्वत्यर्चनवन्दनं सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्ताः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातु ममितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहितो मैत्री यास्यान्या भूतमातरः ताश्च सर्वा नमस्यामि पान्तु मां शरणागतम् एवं स्तुतो महाराज भास्करो लोकभावनः ततो दिवाकरः प्रीतो दर्शयामास पाण्डवं दीप्यमानः स्ववपुषा ज्वलन्निव हुतासनः।